ॐ गणेशाय नमः। अथ द्वितीयोऽध्यायः। सूत उवाच साधु पृष्टं साधवो वस्त्रैलोक्यहितकारकं गुरुं स्मृत्वा भवत्सन्नेहा द्वक्षये तच्छृणु तादरात् वेदान्तसारस्वं पुराणं चैवमुत्तमं सर्वाघोघोद्धारकरं परत्र परमार्थदम् कलिकल्मष विध्वंसी यस्मिच्चिन्वयशः परं विजृम्भते सदा विप्राश्चतुर्वरगफलप्रदम् तस्याध्ययनमात्रेण पुराणस्य द्विजोत्तमाः सर्वोत्तमस्य शैवस्य ते यास्यन्ति सुसद्रतिम् तावद्विजृम्भन्ते पापं ब्रह्माहत्या पुरःसरम् यावच्छिव पुराणं हि नोदेष्यति जगत्यः तावत् कलिं महोत्पाताः सञ्चरिष्यन्ति निर्भयाः यावच्छिव पुराणं हि नोदेष्यति जगत्यः तावत् सर्वाणि शास्त्राणि विवर्तन्ते परस्परं यावच्छेव पुराणं हि नोदेष्यति जगत्यः तावत् स्वस्वरूपं दुर्बोधं शिवस्य महतामपि यावच्छिव पुराणं हि नोदेष्टि जगत्तयोः तावद्यं भटाः क्रूराः सञ्चरिष्यन्ति निर्भयाः यावच्छिव पुराणं हि नोदेष्यति जगत्यः तावत् सर्वपुराणानि प्रगर्जन्ति महीतले यावच्छिव पुराणं हि नोदेष्यति जगत्यः तावत् सर्वाणि तीर्थानि विवादन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति जगत्यः तावत् सर्वे मुधा मन्त्री विवर्तन्ते महीतले यावच्छेव पुराणं हि नोदेष्यति महीतले तावत् सर्वाणि क्षेत्राणि विवर्तन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले तावत् सर्वाणि पीठानि विवर्तन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले तावत् सर्वाणि दानानि विवर्तन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले तावत् सर्वे च ते देवा विवर्तन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले तावत् सर्वे च सिद्धान्ता विवर्तन्ते महीतले यावच्छिव पुराणं हि नोदेष्यति महीतले अस्य शैव पुराणस्य कीर्तनश्रवणाद् द्विजाः फलं वक्तुं न शक्नोमि कातर्सेन मुनिसत्तमाः तथापि तस्य महात्म्यं वक्ष्ये किञ्चित् वो नघाः चित्तमाधाय ऋणुत् व्यासेनोक्तं पुरा मम एतच्छिव पुराणं हि श्लोकं श्लोकार्धमेव च यः पठेत् वक्ति संयुक्तः स पापान्मुच्यते क्षणात् एतच्छिव पुराणं हि यः प्रत्यह मतन्द्रितः यथाशक्ति पठेत् वक्ता स जीवन्मुक्तयुच्यते एतच्छिव पुराणं हि यो भक्त्यार्चयते सदा दिने दिनेश्वमेधस्य फलं प्राप्नोत् संशयम् एतच्छिव पुराणं यः साधारण पदेच्छया अन्यतः ऋणुयात् सोऽपि मत्तो मुच्यते पातकात् एतच्छिव पुराणं यो नमस्कुर्याद् दूरतः सर्वदेवार्चनफलं स प्राप्नोति न संशयः एतच्छिव पुराणं वे लिखित्वा पुस्तकं स्वयं यो दद्यात् शिवभक्तेभ्यस्तस्य पुण्यफलं ऋणु अधीतेषु च शास्त्रेषु वेदेषु व्याकृतेषु च यत्फलं दुर्लभं लोके तत्फलं तस्य सम्भवेत् एतच्छिव पुराणं हि चतुर्दश्यां पोषितः शिवभक्तसभायां यो व्याको करोति स उत्तमः प्रत्यक्षरं
तु गायत्री पुरश्चर्या फलं लभेत् इह भुक्त्वाखिलान् कामानन्ते निर्वाणतां व्रजेत् उपोषितश्च चतुर्दश्यां रात्रौ जागरणाविन्वितः यः पठेत् शृणुयाद्वापि तस्य पुण्यं वदाम्यहं कुरुक्षेत्रादिनिखिलपुण्यतीर्थेश वनेकशः आत्मतुल्यधनं सूर्यग्रहणे सर्वतोमुखे विप्रेभ्यो व्यासमुख्येभ्यो दत्त्वा यत्फलमुञ्चते तत्फलं सम्भवेत् तस्य सत्यं सत्यं न संशयः एतच्छिवपुराणं हि गायते योऽप्यहर्निशम् आज्ञां तस्य प्रतीक्षरेण देवा इन्द्रपुरागमाः एतच्छिवपुराण्यं यः पठत् शृण्वन् हि नित्यशः यद्यत् करोति सत्कर्म तत्कोटिगुणितं भवेत् समाहितः पठेदस्तु तत्र श्रीरुद्र संहितां स ब्रह्माग्नोऽपि पूतात्मा त्रिभिरेव दिनैर्भवेत् तां रुद्रसंहितां त्यस्तु भैरवप्रतिमान्तिके त्रिः पठेत् प्रत्यहं मौनी स कामान्खिलालभेत् तां रुद्रसंहितां यस्तु सम्पठेद्वट बिल्वयोः प्रदक्षिणां प्रकुर्वाणो ब्रह्माहत्या निवर्तते कैलाससंहिता तत्र ततोऽपि परमा स्मृता ब्रह्मस्वरूपिणी साक्षात् प्रणवार्थप्रकाशिका कैलाससंहितायास्तु महात्म्यं वेत्ति शङ्करः कृतस्नं तदर्थं व्यासर्च तदर्थवेद्मयः द्विजाः तत्र किश्चित् प्रवक्ष्यामि कृत्स्थनः वक्तुं न शक्यते यज्ज्ञात्वा तत्क्षणालोकश्चित्तशुद्धिमवाप्नुयात् न नाशयति यत् पापं सारौद्रीसंहिता द्विजाः तन्न पश्याम्यहं लोके मार्गमाणोऽपि सर्वदा शिवेनोपनिषत्सु सन्धुमन्थनोत्पादितां मुदा कुमारायार्पितां तां वैसुधां पीत्वा मरो भवेत् ब्रह्माहत्यादिपापानां निष्कृतिं कर्तुमुद्धतः मासमात्रं संहितां तां पठित्वा मुच्यते ततः दुष्प्रतिग्रह दुर्भोज्य दुरालापादिसम्भवं पापं सकृत्कीर्तनेन संहिता सा विनाशयेत् शिवालये बिल्ववने संहितां तां पठेत्तु यः स यत्फलमवाप्नोति तद्वाचोऽपि न गोचरे संहितां तां पठन् भक्त्या यः श्राद्धे भोजयेत द्विजान् तस्य ये पितरः सर्वे यान्ति शम्भो परं पदम् चतुर्दश्यां निराहारो यः पठेत् संहितां च तां बिल्वमूले शिवः साक्षात् सदैवश्च प्रपूज्यते अप्यन्याः संहितास्तत्र सर्वकामफलप्रदाः उभे विशिष्टे विज्ञेये लीलाविज्ञानपूरिते तदिदं चैवमाख्यातं पुराणं वेदसंहितं निर्मितं तच्छिवेनैव प्रथमं ब्रह्मसमित्तमं विध्यंशं च तथा रौद्रं वैनायकमथोमिकं मात्रं रुद्रिकादशकं कैलासं शतरुद्रकं कोटिरुद्रसहस्राङ्गं कोटिरुद्रं तथैव च वायवीयं धर्मसज्जो पुराणमिति भदेतः संहिता द्वादशमीता महापुण्यतराः मताः तासां संख्या ब्रुवे विप्रा ऋणुतादरतोऽखिलं वित्तेशं 10,000 रुद्रं वैनायकं तथा ओमं मात्रपुराणाख्यं प्रत्येकाष्टसहस्रकं 13,000 हि रुद्रैकादशकं द्विजाः 6,000 च कैलासं शतरुद्रं तदर्थकं कोटिरुद्रं त्रिगुणितमेकादशसहस्रकं सहस्रकोटिरुद्राख्यमुदितं ग्रन्थसंख्यायाः
वायवीयं खाब्धिशतं धर्मं रविसहस्रकं तदेवं लक्षस्कयाकं शैवं संख्यया विभेदत व्यासेन तत्तु संरक्षितं चतुर्विंशत्सहस्रकं शैवं तत्र चतुर्थं वै पुराणं सप्तसंहितं शिवेन कल्पितं पूर्वं पुराणं ग्रन्थसंख्यया शतकोटिप्रमाणं हि पुरा सृष्टो सुविस्तृतिं व्यस्तेष्टादशधा चैव पुराणे द्वापरादिषु चतुर्लक्षेण संक्षिप्ते कृते द्वैपायनादिभिः प्रोक्तं शिवपुराणं हि चतुर्विंशत्सहस्रकं श्लोकानां संख्यया सप्तसंहितं ब्रह्मसंहितं विद्येश्वराख्याया तत्राद्या रौद्रीगेया द्वितीयका तृतीया शतरुद्राख्या कोटिरुद्रा चतुर्थिका पंचमी चैव मौन्याख्या षष्ठी कैलाससंज्ञिका सप्तमी वायव्याख्या सप्तैवं संहितामताः सप्तसंहितं दिव्यं पुराणं शिवसंज्ञकम् वरीवर्ति ब्रह्मातुल्यं सर्वोपरि गतिप्रदम् एतच्छिवपुराणं हि सप्तसंहितमादरात् परिपूर्णं पठेद्यस्तु स जीवन्मुक्त उच्यते श्रुतिस्मृतिपुराणेतिहासागम शतानि च एतच्छिवपुराणस्य नाहर्यन्तकल्पां कलामपि शैवं पुराणममलं शिवकीर्तितं तद्व्यासेन शैवप्रवणेन च सङ्गगृहीतम् सङ्गक्षेपतः सकलजीवगुणोपकारं तापत्रयज्ञमतुलं शिवदं सतामहि विकैतवो धर्म इह प्रगीतो वेदान्तविज्ञानमय प्रधानः अमत्सरान्तर्बुधवेद्य वस्तु सत्सङ्कल्पमन्त्रोद्गत्रिवर्गयुक्तम् शैवं पुराणतिलकं खलु सत्पुराणं वेदान्त वेदविलसत्पर वस्तुगीतम् यो वै पठेत् च ऋणुयात् परमादरेण शम्भुप्रियः स हि लभेत् परमां गतिं वै इति श्रीशिवमहापुराणे प्रथमायां विद्वेश्वर संहितायां मुनिप्रश्नोत्तरवर्णनं नाम द्वितीयोऽध्यायः। ओम नमः शिवाय। शिवजी सदा सहाय। ओम नमः शिवाय। गुरुजी सदा सहाय।